श्रीमद्भगवद्गीता अध्याय 4 दिव्य ज्ञान। श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान मनवे प्राह मनुरिच्वा कवे ब्रवीत् एवं परंपरा प्राप्त मीमं राजर्षयो विदुः सह काले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्योतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुनः तान्यहं वेद सर्वाणि न त्वं वेत्थि परन्तप अजोऽपि सन्नव्यात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतराग भय क्रोधा मन्मयामापुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्थैव भजाम्यहं मम वर्तान्तु वर्तन्ते मनुष्याः पार्थ सर्वशः काङ्गच्छन्तं कर्मणां सिद्धं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चतुर्वर्ण्यं मया सृष्टं गूढकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तार्थमव्ययं न मां कर्माणि लिप्यन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वः पूर्वतरं कृतं किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञक्त्वा मोक्षये शुभात् कर्मणो वापि बोद्धत्वं च विकर्मणः अकर्मणश्च बोद्धत्वं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पविवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मणैभिः प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्ते सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वत्राप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमर्शरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते ब्रह्म अर्पण ब्रह्म हवि ब्रह्मार्गो ब्रह्मणाहुतं ब्रह्मवतेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मग्राव परे यज्ञं यज्ञेनैवोपजुर्हति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निर्जुहति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाइन्द्रियकर्माणि
प्राणकर्माणि चापरे आत्मसंयमयोगाग्रो जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योग्ययज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रताः अपाने जुहति प्राणं प्राणे पानं तथा परे प्राणापानगतिः रुद्ध्वा प्राणायामपरायणः अपरे नियताहाराः प्राणन् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्राह्मणो मुखे कर्मजानिर्विद्धि तन्माश सर्वाणि ज्ञात्वा विमोक्ष्यसे श्रेयान्द्रद्रव्यमयाज यज्ञाज् ज्ञानयज्ञः परन्तप सर्वकर्मखिलं प्राप्त ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतान्यशेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथा धांसि समृद्धोऽग्रे भस्मासः कुरुतेऽर्जुन ज्ञानाग्रे सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति यज्ञशास्त्रदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंययम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं हतस्थं ज्ञानासीनात्मनः चित्वयं संशयं योग मा तिष्ठोत्तिष्ठ भारत।